सुखेन ब्रह्म संस्पर्शम अत्यंतम सुखम अश्नुते सर्वभूतस्थम आत्मानम सर्वभूतानि चात्मनि ईक्षते योग युक्तात्मा सर्वत्र समदर्शन यो माम पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूते स्थितं यो माम भजत्येकत्वं मास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो अयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वाति स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्री भगवान उवाच असंशयं महाबाहु मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्रापयति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयत हि श्रद्धयोपेतो योगाचलित मानसः अप्राप्य योग संसिद्धिं काम गतिं कृष्ण गच्छति कच्चिन्नो भय विभ्रष्ट छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेत्तुम् अर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता नैवोपपद्यते श्री भगवान उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते नहि कल्याण कृत कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योग भ्रष्टो भी जायते अथवा योगिनाम् एव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदि दृशं तत्र तं बुद्धि संयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशु अपि सः जिज्ञासुरपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नात् यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिं पूर्वाभ्यासेन ओम पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशु अपि सः जिज्ञासुरपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नात् यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः श्रद्धावान् भजते यो मां समे युक्ततमो मतः ओम श्री कृष्णाय नमः ओम श्री कृष्णाय नमः ओम श्री कृष्णाय नमः ओम मणिपद्मे हुं ओम चल गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधामसु
तेषु तेषु ते प्रभाव निचया विहिताश्चयेन गोविंदम् आदिपुरुषं तमहं भजामि। भास्वान् यथाश्म सकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय ये च जगदंड विधानकर्ता गोविंदम् आदिपुरुषं तमहं भजामि। ओम अथ श्रीमद्भगवद्गीता त्रयोदशो अध्यायः क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशो अध्यायः। ओम श्री भगवान उवाच इदं शरीरं कौन्तेय ओम श्री भगवान उवाच इदं शरीरं कौन्तेय इदं शरीरं कौन्तेय क्षेत्रम् इत्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्र क्षेत्रज्ञ योर्ज्ञानं यत्तद्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक्च यद्विकार्यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविध पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितः। महाभूतान्यहंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः एतत्क्षेत्रं समासेन सविकारम् उदारितम्। अमानित्वं मदम्भित्वं अहिंसा क्षान्तिरार्यवम् आचार्योपासनं शौचं स्थैर्यं आत्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यं मनहंकार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। असक्तिरणविष्वङ्गः पुत्र दार गृहादिषु नित्यं च समचित्तत्वं इष्टानिष्टोपपत्तिषु। मयि चानन्य योगेन भक्तिरव्यभिचारिणी विविक्त देश सेवित्वं मरतिर्जन संसदे अध्यात्म ज्ञान नित्यत्वं तत्वज्ञानार्थ दर्शनम्। एतज्ज्ञानम् इति प्रोक्तम् अज्ञानम् यदतो अन्यथा ज्ञेयम् यत्तत् प्रवक्ष्यामि यज्ज्ञात्वा अमृतम् अश्नुते। अनादिमत् परम् ब्रह्म न सत्तन्नासत उच्यते सर्वतः पाणिपादम् तत् सर्वतो वक्षि शिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति। सर्वेन्द्रिय गुणाभासं सर्वेन्द्रिय विवर्जितं असक्तं सर्वभृत्येव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानां अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तं इव च स्थितं भूतभर्तृ च तद्येयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परम् उच्यते ज्ञानं येयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं येयं चोक्तं समासतः मद्भक्तः एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृति संभवान् कार्यकरण कर्तृत्वे हेतु प्रकृति रुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतु रुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृति जान गुणान् कारणं गुणसंगुवस्य सत् असत् योनि जन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहे अस्मिन् पुरुषः परः। एवं वेत्ति पुरुषं प्रकृतिं च गुणसह सर्वथा वर्तमानो अपि न स भूयो अभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानम् आत्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये तु एवं मजानन्तः श्रुत्वान्येभ्य उपासते ते अपि चाति तरन्त्येव मृत्युं श्रुतिपरायणाः। यावत् संजायते किञ्चित् सत्त्वं स्थावर जङ्गमं क्षेत्र क्षेत्रज्ञ संयोगात् तत् विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन्नि सर्वत्र समवस्थितं ईश्वरं न हिनस्त्यात्मनात्मानं ततो याति परां गतिं। प्रकृत्येव च कर्माणि
गुणः कर्माणि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूत पृथक् भावम् एकस्थम् अनुपश्यते ततैव च विस्तारं ब्रह्म संपद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मा अयम् अव्ययः शरीरस्थु अपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकं इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवं अन्तरं ज्ञान चक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम श्री कृष्णाय नमः ओम श्री कृष्णाय नमः ओम श्री कृष्णाय नमः ओम श्री परमात्मने नमः ओम रिपीट कीजिए यथा प्रकाशयत्येकः कृत्स्नं लोकं इमं रविः क्षेत्वा परमात्मा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते ॐ यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकं इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवं अन्तरं ज्ञान चक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम श्री कृष्णाय नमः ओम श्री कृष्णाय नमः यथा प्रकाशयत्येकः यथा प्रकाशयत्येकः कृत्स्नं लोकं इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवं अन्तरं ज्ञान चक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ॐ क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूल प्रकृतये नमः सर्वेन्द्रिय गुणद्रष्ट्रे सर्वप्रत्यय हेतवे असदाच्छाय योक्ताय सदा भासाय ते नमः नमो नमस्ते अखिल कारणाय निष्कारणा ओम नमो नमस्ते अखिल कारणाय भूल गया कोई बात नहीं ओम नमो नमस्ते अखिल कारणाय निष्कारणायाद्भुत कारणाय सर्वागमनाय महाणवाय नमोपवर्गाय परायणाय ॐ अथ श्रीमद्भगवद्गीता चतुर्दशो अध्यायः श्री भगवान उवाच परम भूयः प्रवक्ष्यामि ज्ञाननां ज्ञानम् उत्तमम् परम भूयः प्रवक्ष्यामि ज्ञाननां ज्ञानमुत्तमम् यज्ज्ञात्वा न मुनः सर्वे परां सिद्धिमितो गताः ॐ परम भूयः प्रवक्ष्यामि ज्ञाननां ज्ञानमुत्तमम् यज्ज्ञात्वा मुनः सर्वे परां सिद्धिमितो गताः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् ॐ इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः क्या हुआ परम भूयः प्रवक्ष्यामि ज्ञाननां ज्ञानम् उत्तमम् यज्ज्ञात्वा मुनः सर्वे परां सिद्धिमितो गताः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः सर्गे अपि नोपजायन्ते प्रलये न व्यथन्ति च मम यो निर्महद् ब्रह्म तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः संभवन्त्याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः निबध्नन्ति महाबाहो देहि देहिनम् अव्ययम्
तत्र सत्वं निर्मलत्वात् प्रकाशकं मनामयं सुख संगेन बध्नाति ज्ञान संगेन चानघ रजो रागात्मकं विद्धि तृष्णा संग समुद्भवं तन्नि बध्नाति कौन्तेय कर्म संगेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्नि बध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानं आवृत्यतुत्तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सत्वं रजस्तम इति गुणाः प्रकृति संभवाः निबध्नन्ति महाबाहो देहि देहिनम् अव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकं मनामयं सुख संगेन बध्नाति ज्ञान संगेन चानघ रजो रागात्मकं विद्धि तृष्णा संग समुद्भवं तन्नि बध्नाति कौन्तेय कर्म संगेन देहिनां तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्नि बध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानम् आवृत्यतुत्तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहि अस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धिं सत्वम् इत्युत लोभः प्रवृत्तिरारम्भ कर्मणां शमः स्पृहा रजस्येतानि जायन्ते विवृद्धि भरतर्षभ अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्वे प्रवृद्धे तु प्रलयं याति देहभित् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो अज्ञानम् एव च ऊर्ध्वं गच्छन्ति सत्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सुअधिगच्छति गुणानेतान् अतीत्य त्रीन् देही देह समुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतम् अश्नुते अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चेतान् स्त्रीन् गुणानति वर्तते श्री भगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव यो अवतिष्ठति नैङ्गते गुणानेतान् अतीत्य त्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा व्याधि दुःख दोष जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतम् अश्नुते ॐ गुणानेतान् अतीत्य त्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतम् अश्नुते ॐ प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव यो अवतिष्ठति नैङ्गते समदुःखसुखः स्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरस्तुल्य निन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो अव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यतां ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च ॐ